ओम अग्निमूर्धाधिपति मंत्रस्य प्रजापति ऋषिः अग्नि वैशानरो देवताः मम यजमानस्य अभीष्ट सिद्धिपूर्वकः एकदिनात्मकः अभिषेक कर्मणे पूर्णाहुति ओमे ନାରିକେଳଂ ଥୋଇଲେ ତୁ ବାର ନମ୍ବର ଥୋଇଲେ ତାକୁ କେଉଁ ଥୋଇଲେ ସେଇ ଥୋ ନାରିକେଳଂ ଥୋଇଲେ ନାରିକେଳଂ ବିନିଯୋଗ ଥୋନୁ ଇଏଟା ପକେଇବା ହଉନି କି? ବଡ଼ି ବଡ଼ି ପ। ପକାବ ତାକୁ ମୁଁ ପକା। ଓಂ ତତଃ ଓಂ ପ୍ରଜାପତये स्वाहा इदं प्रजापतये, ओं प्रजापतये स्वाहा इदं प्रजापतये, ओं प्रजापतये स्वाहा इदं प्रजापतये, ओं दीपाग्नये स्वाहा इदं दीपाग्नये, पूर्णपात्र अधिष्ठात्री महालक्ष्मी देव्ये स्वाहा इदं महालक्ष्मी देव्ये, ओं महालक्ष्मी देव्ये स्वाहा इदं महालक्ष्मी देव्ये, ओं गणपतये स्वाहा इदं गणपतये, ओं वरुणाय स्वाहा इदं वरुणाय, ओं आदित्यादि नवग्रहेभ्यो स्वाहा इदं आदित्यादि नवग्रहेभ्यो, इन्द्रादि दशदिगपालेभ्यो स्वाहा इदं इन्द्रादिगपालेभ्यो, ओं ग्रामदेवताय स्वाहा इदं ग्रामदेवताय, ओं इष्टदेवताय स्वाहा इदं इष्टदेवताय, श्रीं ह्रीं क्लीं दक्षिणकालिकाय स्वाहा इदं दक्षिणकालिकाय, ओं श्रीं ह्रीं क्लीं दक्षिणकालिकाय स्वाहा इदं दक्षिणकालिकाय, ओं श्रीं ह्रीं क्लीं दक्षिणकालिकाय स्वाहा इदं दक्षिणकालिकाय, भूर्भुवस्वः अष्टादशमातृगणेभ्यो स्वाहा इदं अष्टादशमातृगणेभ्यो, ओं वसुधार देवताभ्यं स्वाहा इदं वसुधार देवताभ्यं, ओं वसुधार देवताभ्यं स्वाहा इदं वसुधार देवताभ्यं, ओं वसुधार देवताभ्यं स्वाहा इदं वसुधार देवताभ्यं। ततः ओं नमो भगवते रुद्राय ईशानेश्वर देवाय स्वाहा इदं ईशानेश्वर देवाय, ओं नमो भगवते रुद्राय ईशानेश्वर देवाय स्वाहा इदं ईशानेश्वर देवाय, नमो भगवते रुद्राय स्वाहा इदं ईशानेश्वर देवाय, ओं ईशानेश्वर देवाय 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 स्वाहा इदं ईशानेश्वर देवाय। नमस्कार। ओं ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्राङ्गवतासं रत्नाङ्कल्पोज्ज्वलाङ्ग करसुमुखम्बरा भीत्यस्तं।